श्री गुरुभ्यो नमः। वंदे वेदांत दीक्षितम्। श्री दशावतार स्तोत्रे अष्टम श्लोकः। अस्मिन् श्लोके श्रीमद् रामस्य अथवा रामावतारस्य उल्लेखः क्रियते। इतः पूर्व श्लोके वर्णितः रामः भिन्नः। यद्यपि उभयोः राम इति संज्ञा साम्यं विद्यते, तथापि अनयोः द्वयोः स्वभाव वैरुध्यं सुमहत्। पूर्वमुक्तं परशुरामः आवेशावतारः, यत्र श्रीरामः पूर्णावतारः अर्थात् भगवतः साक्षात् रूपं मानवशरीरे। आत्मानं मानुषं मन्ये इति तस्य मुखादेव निर्गतं वाक्यमिदं। रामो विग्रहान् धर्मः इति वाल्मीकिवचनमिदम्। एतस्मात् सिद्धं यत् मनुष्येण कथं वर्तितव्यम् इति स्वयं मानवमात्रसन् अस्मान् प्रदर्शयति परमात्मा। रघुरामस्य पराक्रमनिरूपणाय नैके घट्टाः सन्ति श्रीमद्रामायणे, यथा बालकाण्डे श्रीविश्वामित्रमुनेः यागरक्षणार्थं तेन कृतं युद्धं, परशुरामसम्मुखीकरणम्। अरण्यकाण्डे रामेण चतुर्दशसहस्रराक्षसाः एककालेन व्यापादिताः सघट्टः। सुग्रीवाय स्वसामर्थ्यनिरूपणार्थं तेन कृतः बाणप्रयोगः इत्यादि। अत्र श्रीदशावतारस्तोत्रे तादृशघट्टानामेव उपवर्णनं करोति कविः। पारावारपयो विशोषणकलापारीण कालानलज्वालाजालविहारहारिविशिख व्यापारघोरक्रमः सर्वावस्थसकृत्प्रपन्नजनता संरक्षणैकव्रती धर्मो विग्रहवान् अधर्मविरतिं धन्वीस तन्मेतनः। आदौ श्लोकस्य अस्य अन्वयं पश्यामः वयं। पारावारपयः विशोषणकला पारीण कालानल ज्वालाजाल विहारहारी विशिख व्यापार घोरक्रमः सर्वावस्थ सकृत्प्रपन्न जनता संरक्षण एकव्रती धर्मो विग्रहवान् धन्वी नः अधर्म विरतिं तन्वीत। स नः अधर्म विरतिं तन्वीत इति मूलं वाक्यं। स कः इति अत्र अन्यपदानाम् अन्वयो भवति। सः तत्तादृशः कीदृशः इति अग्रे वर्ण्यते। धन्वी धनुर्धारी नः अस्मान् अधर्मविरतिम् अधर्मात् पापकर्मोपक्रमात् विरतिं निराकृतिं। रतिः नाम अनुरक्तिः, तद्विपरीतार्थः विरतिः इति। पापातपाकरोतु निवारयतु इति भावः। तन्वीत तनुविस्तारे इत्यस्माद्धातोः समुत्पन्नोऽयं शब्दः। अधर्मात् अस्माकं विरागं विस्तारयतु इत्यर्थो भवति। सकः पारावारपयो विशोषणकलापारीणकालानलज्वालाजालविहारहारी विशिखाव्यापारघोरक्रमः सर्वावस्थ सकृत्प्रपन्नजनता संरक्षणैकव्रती धर्मो विग्रहवान् इति सशब्दस्य विशेषणत्रितयं दत्तम्। एतैः त्रिभिः विशेषणैः रामस्य पराक्रमः, रामावतारप्रयोजनं, रामस्य स्वभावः इति विषयत्रयं प्रतिपादयति कविः। पराक्रमप्रदर्शनाय श्रीमद् रामायणस्यैव कश्चन घट्टः वर्ण्यते। तदिदं यत् सीतान्वेषणं कुर्वन्तः
सर्वापि वानरसेना रामलक्ष्मणौ च समुद्रतीरं प्राप्नुवन्ति। सम्पाति सहकारेण समुद्रे समुद्रस्य अपरे तीरे लंकायां सीता वर्तते इत्यपि ज्ञास्यन्ति ते। तदधुना समुद्रतरणं तक्षणकर्तव्यं। हनुमतः लङ्कानगरप्रवेशः लङ्कायां सीतायाः उपस्थितिं दृढीकरोति। तस्मिन्नेव काले विभीषणस्य शरणागतिरपि सम्पन्ना। अधुना समुद्रतरणमेव तक्षणकर्तव्यम्। एतदर्थं समुद्रः सहकुर्यादिति समुद्रं प्रतिशेते रामः। दिनत्रयस्य प्रतिशयनानन्तरमपि सागरः न आत्मानं प्रकटीचकार। अनेन रुष्टः रामः लक्ष्मणं शरचापमानयितुम् आदिशति। कथयति च चापमानय सौमित्रे शराश्चाशीविशोपमान् समुद्रं शोषयिष्यामि पद्भ्यां यान्तु प्लवङ्गमाः। इत्यत्र श्लोकः रघुवीरगद्ये प्रतिशयनभूमिकाभूषितपयोधिपुलिना इति चूर्णिका। अयमेव घट्टः चितः आचार्येण रामस्य पराक्रमं वर्णयितुं श्रीदशावतारस्तोत्रेऽपि पदशः अर्थं पश्यामः। पारावारपयः समुद्रजलं विशोषण शुष्कीकरण कला विद्या विद्यायां पारीणः पारंगतः कालानलः प्रलय अग्निः ज्वाला शिखा सहित अग्निः जाल समूह विहार केली क्रीडा हारी चोरः विशिखः बाणः व्यापारः कर्म घोरः उग्रः कर्म तत्कर्मणि क्षमः इति। समुद्रमेव शुष्कीकर्तुम् अपेक्षित प्रलयाग्निसदृशज्वालाजालं लीलया समुत्पादयितुं क्षमः तत्तादृशघोरकर्मणि रतः बाणः यस्य सः इति गम्यते अस्य पङ्क्तेः अर्थः। दुष्टशिक्षणं शिष्टरक्षणमिति अवतारप्रयोजनं यद्यपि वर्तते, श्रीमद्रामायणस्य मूलं प्रयोजनं तावत् शरणागतरक्षणम् अथवा शरणागतिसिद्धान्तप्रस्थापनमिति कथ्यते पूर्वाचार्यैः। अत एव अत्र सर्वावस्थसकृत्प्रपन्नजनता संरक्षणैकव्रती इत्युक्तं। श्रीमद्रामायणस्य अयं श्लोकः प्रसिद्धः। सकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यो ददामि एतत् व्रतं मम इति। सर्वावस्थसकृत्प्रपन्नजनता सर्वासु दशासु एकवारं शरणागतस्य जनस्य अथवा अत्र जनता इत्यस्य जनसमूहः इत्यपि अर्थः वर्ण्यते। संरक्षणैकव्रती परिरक्षणमेव एकमात्रव्रतं यस्य सः श्रीमद्रामायणशरणागतिश्लोकसारोऽयं। श्रीमद्रामायणम् अत एव शरणागतिशास्त्रमित्यपि अभिधीयते। इतोप्यग्रे तृतीयं विशेषणं तावत् धर्मो विग्रहवान् धर्मः विग्रहवान् मूर्तीभूतः धर्मः। आहत्य तात्पर्यम् अपरं समुद्रमेव शुष्कीकर्तुम् अपेक्षितज्वालाजालसमुत्पादनक्षमः बाणः यस्य सः। एकवारं शरणागतः शरणागतोऽस्मि इति उच्यते तदानीमेव आश्रितजनसंरक्षणे संसिद्धः सर्वदा। तदेव व्रतमिव आचरति यः सः एवञ्च धर्म एव मूर्तीभूतः श्रीरामः अस्मान् पापात् निवारयतु अथवा अधर्मेभ्यो अस्माकं विरक्तिं कल्पयतु विस्तारयतु इत्यर्थो भवति। श्रीमते निगमान्तमहादेशिकाय नमः। पारावारपयो विशोषणकलापारीण कालानलज्वालाजाले
व्यापार घोर क्रमः सर्वावस्थ सकृत प्रपन्न जनता संरक्षणैक व्रति धर्मो विग्रहवान अधर्म विरतिं धन्वीस तन्वीस